संकल्पित प्रकारेण सह कुटुम्बोद्भवानां यजमानस्य गोत्रोद्भवस्य नामधेयस्य नल्लकम्मडि गोत्रोद्भवस्य केतिरेड्डि वेङ्कटरामरेड्डि नामधेयस्य सुप्रिया नाम्न्याः जयसूर्य प्रताप रेड्डि नामधेयस्य कलावतम्म नाम्न्याः सह कुटुम्बानां क्षेमस्थैर्य धैर्यवीर्य विजयामयाय आरोग्य ऐश्वर्याभिवृद्ध्यर्थं सर्वार्थकाम्य मोक्षाख्य चतुर्विधफलपुरुषार्थसिद्ध्यर्थं आध्यात्मिकादि आदिदैविकादि श्री चौडेश्वरी देवता दिव्यानुग्रह सिद्ध्यर्थं त्रयात्मिक सम्प्रोक्षण महाकर्मणि अष्टोत्तर शतनामावलि पूजां च करिष्ये। ओम प्रकृते नमः नमः विकृत्यै नमः ॐ विद्यायै नमः सर्वभूतहितप्रदायै नमः श्रद्धायै नमः विभूत्यै नमः सुरभ्यै नमः परमात्मिकायै नमः वाजये नमः पद्मालयायै नमः पद्मायै नमः सुजये नमः स्वाहायै नमः सुधायै नमः सदायै नमः धन्यायै नमः हिरण्मये नमः लक्ष्मी नमः नित्यपुष्पायै नमः विभावर्यै नमः आदित्यै नमः देव्यै नमः वसुधायै नमः वसुधायै नमः वसुधारण्यै नमः कामदायै नमः श्रीमदायै नमः श्रीरोहाय नमः अनुग्रहणायै नमः दुर्गायै नमः वरदायै नमः हरिवल्लभायै नमः अशोकायै नमः अमृतायै नमः दीप्तायै नमः लोकशोकविनाशिन्यै नमः धर्मनिलयायै नमः करुणायै नमः लोकमात्रे नमः पद्मप्रियायै नमः पद्माक्षे नमः पद्मसुन्दर्यै नमः पद्मोद्भवायै नमः पद्मायै नमः पद्मनाभप्रियायै नमः रमायै नमः। ॐ श्री चौडेश्वरी देवताभ्यो नमः। नानाविधपरिमलपुष्प समर्पयामि। ॐ प्रापयामि। ॐ मूर्धानं दिवो हरदिं पृथिविजावेश्वानरमृताय जातमग्न्यो कविं सम्राजमदितं जनानामासन्नामात्र जनयन्त्वदेवा। ॐ मध्ये पश्य जातवेदो पद्मं नृतकृमा वशोगस्य वक्ष्यमावहदेवनन्ददिशो रजा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवे नारायण नमोऽस्तुते। जय बोलो श्री चौडेश्वरी माता की जय। बोलो नंदवरम चौडेश्वरी माता की जय। ओम संयमेवावरुन्धे श्रीदेवादे पुनर्निवेद्याः क्षेममेवास्त्रस्य वातावः क्षेममेवावरुन्धे चित्ता नक्षत्रं भवति चित्रं वा एतत् कर्म यदस्य मेधसमृद्ध्यैः नवो नवो भवति जायमानो नामेते गृहे भागं देवेभ्यो विदधात्यायन्ति चन्द्रमास्तिरनिलेखमायोः यो वेदां वेदा अमृतेनाहृतां पुरे तस्मै ब्रह्मज ब्रह्माचार्य कीर्तिमुर्जां ददो। नवो नवो भवति जायमानोऽन्नाकेतुर्गदामेत्यग्रे भागं देवेभ्यो विदधात्यायन्ति चन्द्रमास्तिरति दीर्घमायोः शतमानं भवति शताय पुरुषस्य तेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति। तिष्ठति। आयुरारोग्य ऐश्वर्य धनकनक राजकीयायाम् उत्तीर्णत विजयलक्ष्मी अनुग्रह प्रसाद परिपूर्णता सिद्धिरस्तु। शतमानं भवति शतायुः पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति दीर्घमायुः। मनोभीष्ट चौडेश्वरग्रह सिद्धिरस्तु। जय बोलो నందవరం చౌడేశ్వరి మాతకి, జై బోలో పెద్దకోట్ల చౌడేశ్వరి మాతకి। సాఫ్ట్వేరా సాఫ్ట్వేరా రియల్ ఎస్టేటా పడిపోయిందని లేపుతున్నావా? బాగున్నా హీరో. Thanks sir. Hero sir తీసుకోరా కొంచెం పక్కరారా, పక్కరారా, కొంచెం పక్కరానరా. బాగున్నా ఆరోగ్యంతో బాగుందా? ఏమ్మా బాగున్నారా? సరే ఏం చదువుతున్నావా? బాగా చదువుకో. మీరు కొంచెం రా. బాగున్నావా? బాగున్నావా? ఎప్పుడు వస్తే? మేము ఆ రోజు నుంచి ఇక్కడే ఉన్నాం. ఏడో కార్లో చూస్తున్నా బయలుదేరినట్టు. ఏడాడు ఉండ్రే.